सर्वत्र गोविंद नाम संकीर्तनम गोविंद गोविंद दशकम 74 भगवत मथुरापुरी प्रवेश श्लोकास 1-5 संप्राप्तो मथुरां दिनाद विगमे संप्राप्तो मथुरां दिनाद विगमे संप्राप्तो मथुरां दिनाद विगमे तत्रांतरस्मिन् वसन तत्रांतरस्मिन् वसन तत्रांतरस्मिन् वसन आरामे विहितासन सखिजनैः आरामे विहितासन सखिजनैः आरामे विहितासन सखिजनैः यातपुरीमीक्षितुम् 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 प्रापो राजपथं शिरश्रुतिदृत प्रापो राजपथं शिरश्रुतिदृत प्रापो राजपदं चिरश्रुतिदृत व्यालोक कौतूहल व्यालोक कौतूहल व्यालोक कौतूहल श्रीपुंसोद्यतगण्य पुण्यनिगलैः श्रीपुंसोद्यतगण्य पुण्यनिगलैः श्रीपुंसोद्यतगण्य पुण्यनिगलैः आकृष्यमाणो नु किम् आकृष्यमाणो नु किम् आकृष्यमाणो नु किम् संप्राप्तो मधुरां दिनाद विगमे तंत्रांतरस्मिन् वसन आरामे विहितासन सखिजनैः यातपुरीमीक्षितुम् प्रापो राजपथं चिरश्रुतिदृत व्यालोक कौतूहल श्रीपुंसोद्यतगण्य पुण्यनिगलैः आकृष्यमानो नु किम्। त्वत्पादद्युतिवत्सरागसुभगाः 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 त्वन्मूर्तिवद्योषितः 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 संप्राप्ता विलसद्वयोधररुचो संप्राप्ता विलसद्वयोधररुचो संप्राप्ता विलसद्वयोधररुचो लोलाभवदृष्टिवत् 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 हारिण्यस्त्वदुरस्थली वदयिते हारिण्यस्त्वदुरस्थली वदयिते हारिण्यस्त्वदुरस्थली वदयिते मन्दस्मितप्रौढिवत् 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 नैर्मल्योल्लसिता कचौघरुचिवद् नैर्मल्योल्लसिता कचौघरुचिवद् नैर्मल्योल्लसिता कचौघरुचिवद् राजत्कलापाश्रिता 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 त्वत्पादद्युतिवत्सरागसुभगा त्वन्मूर्तिवद्योषितः संप्राप्ता विलसत्पयोधररुचो लोलाभवदृष्टिवत्
हारिण्यस्त्वदुरस्थली वदयिते मन्दस्मित प्रौढिवत् नैर्मल्योलसिता कछौगरुचिवत् राजत्कलापासिता। तासाम् आकलयन् अपाङ्गवलनैः मोदं प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकम् कञ्चित् पटीं प्रार्थयन् कस्ते दास्यति राजकीयवसनम् याहीति ते नोदितः सद्यस्तस्य करेण शीशमकृताः सोऽप्याप पुण्यां गतिम् तासाम् आकलयन्न पाङ्गवलनैः मोदं प्रहर्षाद्भुत व्यालोलेषु जनेषु तत्र रजकम् कञ्चित् पठिं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीशमकृता सोऽप्याप पुण्यां गतिम्। भूयो वायकमेकमायतमतिम् तोषेण वेषोचितम् दाश्वांसं स्वपदं निनेत सुकृतम् को वेद जीवात्मना माला कृतामानितो भक्तिं तेन वृथा दिदेशित पराम् लक्ष्मीं च लक्ष्मीपते भूयो वायकमेकमायतमतिम् तोषेण वेषोचितम् दास्वांसं स्वपदं निनेत सुकृतम् को वेद जीवात्मना मालाभिस्तपकैथवैरपि पुनर्
माला कृता मानितो भक्तिं तेन वृतां दिदेशितपरां लक्ष्मी च लक्ष्मीपते। कुब्जामब्ज विलोचनापति पुनः दृष्ट्वांगरागे तया दत्ते साधु किलांगराग मददाः तस्या महान्तं हृदि चित्तस्थामृजुतामथप्रथयितुम् गात्रेऽपि तस्या स्फुटम् गृह्णन्मञ्जुकरेण तामुदनयः तावज्जगत्सुन्दरीम् कुब्जामब्जविलोचनापति पुनः दृष्ट्वांगरागे तया दत्ते साधु किलांगरागमददाः तस्या महंतं हृदि चित्तस्थामृजुतामथ प्रथयितुं गात्रेऽपि तस्या स्फुटं गृह्णन्मञ्जुकरेण तामुदनयः तावज्जगत्सुन्दरी। सर्वत्र गोविंद नाम संकीर्तनम् गोविंद गोविंद। लाइक शेयर एंड सब्सक्राइब टू आन्मीक सारन।